ॐ गं गणपतये नमः। श्री ललिता सहस्रनामावलिः। ॐ श्रीमात्रे नमः। ॐ श्री महाराज्ञै नमः। ॐ श्रीमत्सिंहासनेश्वर्यै नमः। ॐ चितग्निकुण्डसम्भूतायै नमः। ॐ देवकार्यसमुद्यतायै नमः। ॐ उद्यद्भानुसहस्राभायै नमः। ॐ चतुर्बाहुसमन्वितायै नमः। ॐ रागस्वरूपपाषाढ्यायै नमः। ॐ क्रोधाकाराङ्कुशोज्ज्वलायै नमः। ॐ मनोरूपेक्षुकोदण्डायै नमः। ॐ पञ्चतन्मात्रसायकायै नमः। ॐ निजारूणप्रभापूरमज्जद्ब्रह्माण्डमण्डलायै नमः। ॐ चम्पकाशोकपुन्नागसौगन्धिकलसत्कचायै नमः। ॐ कुरुविन्दमणिश्रेणीकनत्कोटिरमण्डितायै नमः। ॐ अष्टमीचन्द्रविभ्राजदलीकस्थलशोभितायै नमः। ॐ मुखचन्द्रकलङ्गाभ मृगन्नाभिविशेषकायै नमः। ॐ वदनस्मरमाङ्गल्यगृहतोरणचिल्लिकायै नमः। ॐ वक्त्रलक्ष्मीपरिवाहचलन्मीनाभलोचनायै नमः। ॐ नवचम्पकपुष्पाभनासादण्डविराजितायै नमः। ॐ ताराकान्तितिरस्कारिनासाभरणभासुरायै नमः। ॐ कदम्बमञ्जरीक्लृप्तकर्णपूरमनोहरायै नमः। ॐ ताटङ्कयुगलीभूततपनोडुपमण्डलायै नमः। ॐ पद्मरागशिलादर्शपरिभाविकपोलभुवे नमः। ॐ नवविद्रुमबिम्बश्रीन्यक्कारिदशनच्छदायै नमः। ॐ शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वलायै नमः। ॐ कर्पूरवीटिकामोदसमाकर्षदिगन्तरायै नमः। ॐ निजसल्लापमाधुर्यविनिर्भस्तितकच्छप्यै नमः। ॐ मन्दस्मितप्रभापुरमज्जत्कामेशमानसायै नमः। ॐ अनाकलितसादृश्यचिबुकश्रीविराजितायै नमः। ॐ कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरायै नमः। ॐ कनकाङ्गदकेयूरकमनीयभुजान्वितायै नमः। ॐ रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्वितायै नमः। ॐ कामेश्वरप्रेमरत्नमणिप्रतिपणस्तन्यै नमः। ॐ नाभ्यालवालरोमालिलताफलकुचद्वयै नमः। ॐ लक्ष्यरोमलताधारतासमुन्नेयमध्यमायै नमः। ॐ स्तनभारदलन्मध्यपट्टबन्धवलित्रयायै नमः। ॐ अरुणारुणकौसुम्भवस्त्रभास्वत्कटितट्यै नमः। ॐ रत्नकिङ्किणिकारम्यरशनधामभूषितायै नमः। ॐ कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्वितायै नमः। ॐ माणिक्यमुकुटाकारजानुद्वयविराजितायै नमः। ॐ इन्द्रगोपपरिक्षिप्तस्मरतृणाभजङ्गिकायै नमः। ॐ गूढगुल्फायै नमः। ॐ कूर्मपृष्ठजयिष्णुप्रपदान्वितायै नमः। ॐ नखदीदितिसञ्चन्ननमज्जनतमोगुणायै नमः। ॐ पदद्वयप्रभाजालपराकृतसरोरुहायै नमः। ॐ शिञ्चानमणिमञ्जीरमण्डितश्रीपदाम्बुजायै नमः। ॐ मरालीमन्दगमनायै नमः। ॐ महालावण्यशेवधये नमः। ॐ सर्वारुणायै नमः। ॐ अनवद्याङ्ग्यै नमः। ॐ सर्वाभरणभूषितायै नमः। ॐ शिवकामेश्वराङ्गस्तायै नमः। ॐ शिवायै नमः। ॐ स्वाधीनवल्लभायै नमः। ॐ सुमेरुमध्यशृङ्गस्थायै नमः। ॐ श्रीमन्नगरनायिकायै नमः। ॐ चिन्तामणिगृहान्तस्थायै नमः। ॐ पञ्चब्रह्मासनस्थितायै नमः। ॐ महापद्माटवीसंस्थायै नमः। ॐ कदम्बवनवासिन्यै नमः। ॐ सुधासागरमध्यस्थायै नमः। ॐ कामाक्ष्यै नमः। ॐ कामदायिन्यै नमः। ॐ देवर्षिगणसङ्घातस्तूयमानात्मवैभवायै नमः। ॐ भण्डासुरवधोद्युक्तशक्तिसेनसमन्वितायै नमः। ॐ सम्पत्करिसमारूढसिन्दूरव्रजसेवितायै नमः। ॐ अश्वारूढधिष्ठिताश्वकोटिकोटिभिरावृतायै नमः। ॐ चक्रराजरथारूढसर्वायुधपरिष्कृतायै नमः। ॐ गेयचक्ररथारूढमन्त्रिणीपरिसेवितायै नमः। ॐ किरीचक्ररथारूढदण्डनाथापुरस्कृतायै नमः। ॐ ज्वालामानिनिकाक्षिप्तवह्निप्राकारमध्यगायै नमः। ॐ भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षितायै नमः। ॐ नित्यापराक्रमाटोपनिरीक्षणसमुत्सुकायै नमः। ॐ भण्डपुत्रवधोद्युक्तबालविक्रमनन्दितायै नमः। ॐ मन्त्रिण्यम्बा विरचितविशङ्गवधतोषितायै नमः। ॐ विशुक्रप्राणहरणवाराही वीर्यनन्दितायै नमः। ॐ कामेश्वरमुखालोककल्पितश्रीगणेश्वरायै नमः। ॐ महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षितायै नमः। ॐ भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिण्यै नमः। ॐ कराङ्गुलिनकोत्पन्ननारायणदशाकृत्यै नमः। ॐ महापाशुपतास्राग्निर्दग्धासुरसैनिकायै नमः। ॐ कामेश्वरास्त्रनिर्दग्धसबण्डासुरशून्यकायै नमः। ॐ ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवायै नमः। ॐ हरनेत्राग्निसन्दग्धकामसञ्जीवनौषधये नमः। ॐ श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजायै नमः। ॐ कण्ठादकटिपर्यन्तमध्यकूटस्वरूपिण्यै नमः। ॐ शक्तिकूटैकतापन्नकट्यदो भागधारिण्यै नमः। ॐ मूलमन्त्रात्मिकायै नमः। ॐ मूलकूटत्रयकलेबरायै नमः। ॐ कुलामृतैकरसिकायै नमः। ॐ कुलसङ्केतपालिन्यै नमः। ॐ कुलाङ्गनायै नमः। ॐ कुलान्तस्थायै नमः। ॐ कौलिन्यै नमः। ॐ कुलयोगिन्यै नमः। ॐ अकुलायै नमः। ॐ समयान्तस्थायै नमः। ॐ समयाचारतत्परायै नमः। ॐ मूलाधारैकनिलयायै नमः। ॐ ब्रह्मग्रन्थिविभेदिन्यै नमः। ॐ मणिपूरान्तरुदितायै नमः। ॐ विष्णुग्रन्थिविभेदिन्यै नमः। ॐ आज्ञाचक्रान्तरालस्थायै नमः। ॐ रुद्रग्रन्थिविभेदिन्यै नमः। ॐ सहस्राराम्बुजारूढायै नमः। ॐ सुदासाराभिवर्षिण्यै नमः। ॐ तटिल्लतासमारुच्यै नमः। ॐ षट्चक्रोपि संस्थितायै नमः।